सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। एकादशं दशकं प्रथमः श्लोकः। क्रमेण सर्गे परिवर्धमाने कदापि दिव्याः सनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश। पदच्छेदः। क्रमेण सर्गे परिवर्धमाने कदापि दिव्याः सनकादयः ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश। अन्वयः। हे मारुतमन्दिरेश, सर्गे क्रमेण परिवर्धमाने सति कदापि दिव्याः ते सनकादयः भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे। भगवतः प्रपञ्चसृष्टिं वर्णयित्वा वराहावतारं वर्णयिष्यन् आदौ तद्बीजभूतं हिरण्याक्षोत्पत्ति तदीय दुश्चरित्रादिकं वर्णयितुम् उपक्रमते। अस्मिन् दशके सनकादीनां वैकुण्ठप्राप्तिः, जयविजयशापः, हिरण्यकशिपु हिरण्याक्षयोः जननं, हिरण्याक्षस्य पराक्रमश्च प्रतिपादिताः। इन्द्रवज्रोपेन्द्रवज्रयोर्मेलनेन उपजातिवृत्तम्। भागवते तृतीये स्कन्धे पञ्चदशे, षोडशे, सप्तदशे च अध्यायेषु वर्णितस्य विषयस्य सङ्ग्रहः अस्मिन् दशके दृश्यते। अथ दुष्टासुराणां नाशाय तत्पीठिकारूपेण सनकादिकर्तृकं भगवदनुचरयोः जयविजययोः शापं वर्णयति। हे मारुतमन्दिरेश, मारुतस्य मन्दिरं मारुतमन्दिरं, तत्रत्यः ईशः मारुतमन्दिरेशः। सम्बुद्धौ मारुतमन्दिरेश, वायुपुराधीश। सर्गे क्रमेण परिवर्धमाने, सृष्टिकर्मणि क्रमेण परिवर्धमाने, क्रमशः परितः वृद्धिम् उपगच्छति सति, सृष्टेः वर्धनसमये कदापि कदाचित् कालस्य अशक्य निर्णयत्वात् कदापि इति भावः। कदापि दिव्याः ते सनकादयः, दिव्याः दिवि भवाः, सात्विकाः इत्यर्थः, अप्राकृताः, अनेन तेषां यथेच्छं वैकुण्ठनिलयप्राप्तौ सामर्थ्यं सूच्यते। तेषां विकुण्ठनिलयप्राप्त्यधिकारः ध्वन्यते। दिव्याः ते ब्रह्मणो मानसपुत्रा इति प्रसिद्धाः ते सनकादयः। सनकः, सनन्दः, सनातनः, सनत्कुमारः इत्येवं चत्वारः कुमाराः। दशमे दशके तृतीये श्लोके तेषां सृष्टिः अस्माभिः दृष्टा। तावत् ससर्ज मनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारम् इति। ते त्वत्पादभक्तिरसिकाः इत्यपि दृष्टम्। सनकादयः भवद्विलोकाय, भवतः विलोकनार्थं, भगवन्तं विष्णुं द्रष्टुं, विकुण्ठलोकं वैकुण्ठनिलयं भगवतः स्थानं प्रपेदिरे प्राप्तवन्तः प्राप्ताः। प्रपूर्वकात् पद गतौ इत्यस्मात् लिट्लकारे आत्मनेपदे प्रथमपुरुषबहुवचनं रूपम्। भागवते श्लोकः। त एकदा भगवतो वैकुण्ठस्यामलात्मनः ययुर्वैकुण्ठनिलयं सर्वलोकनमस्कृतम्। भगवतः अमलात्मनः वैकुण्ठस्य नारायणस्य सर्वलोकनमस्कृतं वैकुण्ठनिलयं वैकुण्ठलोकं ते सनकादयः एकदा ययुः प्राप्तवन्तः।
ब्रह्मणः सृष्टिकर्मणि क्रमेण वृद्धिम् उपगच्छति सति कदाचित् दिव्याः ब्रह्मणः मानसपुत्राः इति प्रसिद्धाः सनकः सनन्दः सनत्कुमारः सनातनः इत्येवं ते चत्वारः कुमाराः भगवन्तं विष्णुं वन्दितुं भगवतः आवासस्थानभूतं वैकुण्ठं प्रापुः इति सारः। क्रमेण सर्गे परिवर्धमाने कदापि दिव्याः सनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।